श्रीमदप्पय्यदीक्षितेन्द्ररचिता हरिहराभेदस्तुतिः मारमणमुमारमणं फणधरतल्पम् फणाधराकल्पम् मुरमथनम् पुरमथनम् वन्दे बाणारिमसमबाणारिम् गोनयनमिलानयनं रविशशिनेत्रं रविन्दुवन्ह्यक्षम् स्मरतनयं गुहतनयम् वन्दे वैकुण्ठमुडुपतीचूडम् कृष्णतनुमुमार्धतनुं श्वशुरगृहस्थं सुमेरुशृङ्गस्थम् दशवपुषं वसुवपुषम् वन्दे भूजानिमखिलभूपालम् क्रुध्रदरमुदग्निधरं जलधिसुताकान्तमगजाकान्तम् गरुडस्थं वृषभस्थं वन्दे पञ्चास्त्रमखिलदिग्वस्त्रम् ब्रह्मसुतमृगातिनुतम् गजगिरिवासं गजेन्द्रचर्माङ्गम् सुरशरणं हरिशरणं वन्दे भूदारमखिलभूदारम् पार्थसखमुपात्तमखं जलधरकान्तिं जलन्धरारातिं विधितनयं गुहतनयं वन्दे नीलेशमखिलभूतेशं पीतपटमरुणजटम् परिमलदेहं पवित्रभूत्यङ्गम् जलजकरं डमरुकरं वन्दे योगस्थमखिलयोगीड्यं चक्रकरमभयकरं मणिमयभूषं फणामणिभूषं विधृतधनुं गिरिधनुषं वन्दे गोविन्दमनघगोवाहम् वस्ताम पिशंगम वसनम दिशो वरुत्मता या तो ककुदम तो व्रा तो वृत्य तो वीरंगे भेदो न मे सैत्म य धा नीम्भार्वाजकुजलधिस्तु निहोत्रि मीमाधन्य श्रीकंठमत प्रतिष्ठापनाचार्य चतुरधिक शत प्रबंध निर्वाहक्रीमद्वैतव्याचार्य विश्वजिद्याजी श्रीरंगराजाध्वरिवरसून मद्पय्य दीक्षितेन्द्र रचिता ही संपूर्ण